ॐ श्री परमात्मने नमः। अष्टादशोऽध्यायः। श्रीभगवानुवाच मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। अर्जुन, त्वं मय्येव अनन्यमनाः भव, मम अनन्यभक्तो भव, मां प्रति श्रद्धायुतो भव, मामेव नमनं कुरु। एवं विधिना एव त्वं मां प्राप्स्यसि। इदं सर्वं त्वां सत्यप्रतिज्ञया वदामि, कुतो हि त्वं मम अत्यन्तप्रियः। पूर्वमुक्तं तेनेश्वरः हृदयदेशे वसति, तस्य शरणं गृहाण। अत्र तु कथयति श्रीकृष्णः, मम शरणमागच्छ। इदम् अतीव गोपनीय रहस्ययुक्तं वचनं शृणु, यन्मम शरणागतो भव। वस्तुतः योगेश्वरः श्रीकृष्णः किं वक्तुं वाञ्छति? एतदेव यत् साधकस्य कृते सद्गुरोः शरणं नितान्तम् आवश्यकमस्ति। श्रीकृष्ण आसीत् एकः पूर्णयोगेश्वरः। धन्यवादः।